नमस्कार मित्राणि, शुभसन्ध्या। इतः पूर्वं वयं षड्भागेषु संस्कृतभाषामनोविज्ञानं पुनश्च शिक्षणपद्धतीनां सम्पर्के विस्तृतरूपेण आलोचनां कृतवन्तः एव। अद्य पुनः वयं सप्तमभागे इतोपि केचन संस्कृतभाषामनोविज्ञानं पुनश्च शिक्षणपद्धति। अद्य किञ्चित् तत्र इतोपि योजितम् अस्ति, तद्भवति संस्कृतव्याकरणसम्बन्धीयः प्रश्नः। ये प्रश्नः परीक्षादृष्ट्या अपि महत्त्वपूर्णाः सन्ति, सत्त्वविधि नत्वविधिसम्बन्धीयाः अपि सन्ति। तादृशान् प्रश्नान् अद्य वयम् अत्र आलोचनां कुर्मः एव। आरम्भं कुर्मः। एतावत् अत्र ये नूतनाः सन्ति ते तु सब्स्क्रैब् कुर्वन्तु। पुनश्च संस्कृतस्य शिक्षकतानिमित्तम् अथवा अध्यापकनिमित्तं प्राध्यापकनिमित्तं यदि भवन्तः नियुक्तिसम्पर्के सूचनाः प्राप्तुम् इच्छन्ति ते इन्स्टाग्राम् मध्ये फलो कुर्वन्तु। संस्कृत मीडियम् इति अस्ति इन्स्टाग्राम्। ततः भवन्तः प्रत्येकसूचनामपि प्राप्स्यन्ति एव। तद्वदेव विषयस्य PDF प्राप्तुम् इच्छन्ति चेत् टेलिग्राम् मध्ये प्रविशन्तु। इतः भवन्तः प्रत्येकविषयस्य PDF आदिकं प्राप्स्यन्ति। एतदासीत् एव ह्यस्तन एव प्रश्नमासीत्, यस्य उत्तरम् अहं मम कथनकाले एव वीडियो पौज् अभवत्, यस्मात् कारणात् तत्र उत्तरमेव न आसीत्। गतेन अहं कक्ष्यासमये एव दृष्टवान्। प्रश्नः भवति, अधस्तनेषु किं संस्कृतशिक्षणस्य सामान्यम् उद्देश्यं न भवति? तत्र आसीत् भाषणं लेखनं, छात्राणां शब्दज्ञानस्य अभिवर्धनं, कल्पनाशक्तेः विकासः, भाषातत्त्वानां ज्ञानं। पश्यामः चेत् अत्र समीचीनम् उत्तरं भवति भाषातत्त्वानां ज्ञानम्। एतत् आवश्यकता न भवति एव। यतोहि पश्यन्तु, भाषायाः किं महत्त्वम् अस्ति, संस्कृतभाषायाः किं महत्त्वम् अस्ति, एतद् छात्राणां संस्कृतशिक्षणस्य सामान्य उद्देश्यं नास्ति एव। संस्कृतभाषायाः किं महत्त्वम् अस्ति, संस्कृतभाषा वैज्ञानिकभाषा किमर्थमस्ति, एतस्मिन् विषये एव संस्कृतभाषापाठनस्य सामान्य उद्देश्यं न भवति। अतः सम्यक् विकल्पः अत्र भाषातत्त्वानां ज्ञानम् इति भवति एव। एतत् उत्तरं ह्यस्त नाम तत्र वीडियो मध्ये न आसीत् एव, तत्र काचित् समस्या कारणात् एव न आसीत्। अन्य एकं प्रश्नमस्ति, पश्यन्तु, भारतीयशैक्षिक इतिहासे कदा महत् परिवर्तनं जातम्? एतत् भवति अष्टादशशताब्द्यामेव। अष्टादशशताब्द्यामेव भारतस्य शिक्षाक्षेत्रे महत् परिवर्तनं भवति। तद् भवति 1835 कालः अस्ति। 1835 इति समये एव भारतस्य शिक्षाक्षेत्रे महत् परिवर्तनं भवति। 1835 अत्र सम्यक् रूपेण लेखनकार्यं न भवति, तत्र काचित् समस्या कारणात्। तस्मिन् समये आङ्ग्लसर्वकारः एव मेकाल् महोदयमेव भारते शिक्षा क्षेत्रे नियोजनं करोति। तस्य जन्म अपि 1809 तः 1859 पर्यन्तम् एवमेव लघुकालात्मकः अस्ति। भारते एव तमेव 1835 तमेव शिक्षा दायित्वे एव आङ्ग्लसर्वकारः योजयति। तस्मिन् समये एव भारते एव अष्टादशशताब्द्यामेव भारते शैक्षिक इतिहासे महत् परिवर्तनम् एव भवति। परवर्ती अद्यतनप्रश्नान् आरम्भं कुर्मः। अधोलिखितेषु पञ्चतन्त्रस्य अंशः न वर्तते। एतेषु पञ्चतन्त्रस्य अंशः कः नास्ति? मित्रभेदः, मित्रप्राप्ति, विद्याप्राप्ति, लब्धप्रणाश। पञ्चतन्त्रस्य विषये स्वतन्त्रम् एकं वीडियो निर्मितवान् एव, तद् गत्वा द्रष्टुं शक्नुवन्ति। पञ्चतन्त्रविषये किं वदति? पञ्चतन्त्रस्य रचनाकारः भवति विष्णुशर्मा। पञ्चानां तन्त्राणाम् अत्र समाहारः अस्ति, तस्मात् कारणात् ग्रन्थस्य नाम भवति पञ्चतन्त्रम् इति। यथा तत्र पञ्चतन्त्राणि कानि सन्ति? मित्रभेदः, मित्रप्राप्ति, पुनश्च अस्ति काकोलुकीयः, लब्धप्रणाशः, पुनश्च अपरिचितकारकम्। एवं प्रकारेण तत्र पञ्चतन्त्राः सन्ति, इत्युक्ते पञ्चविभागाः सन्ति। तस्मात् कारणात् तस्य नाम भवति पञ्चतन्त्रम् इति। पञ्चतन्त्रविषये स्वतन्त्रं वीडियो अस्ति एव। यदि एतावत् भवन्तः न दृष्टवन्तः पञ्चतन्त्रस्य मङ्गलाचरणं किम् अस्ति, एतेषु विषयेषु तत्र वीडियो अस्ति, गत्वा भवन्तः द्रष्टुम् अर्हन्ति एव। अत्र सम्यक् उत्तरं किं भवति भवन्तः अपि वक्तुं शक्नुवन्ति। पूर्वमेव उक्तवान्, पञ्चतन्त्रस्य विभागाः सन्ति मित्रभेदः, मित्रप्राप्ति अथवा मित्रलाभः, पुनश्च अस्ति विद्याप्राप्ति, लब्धप्रणाश। अतः एतेषु कः न आगच्छति? विद्याप्राप्ति इति न आगच्छति। क्षम्यताम्, अत्र विद्याप्राप्ति न आगच्छति। के सन्ति पञ्चतन्त्रस्य विभागाः? मित्रभेदः, मित्रप्राप्ति, लब्धप्रणाशः, काकोलुकीयः, अपरिचितकारकं। किन्तु विद्याप्राप्ति इति विषयः तत्र न उल्लिखितः अस्ति। अतः समुचितविकल्पः विद्याप्राप्ति इति भवति। परवर्ती प्रश्नं पश्यन्तु। द्वितीयप्रश्नः अस्ति, नक्तं दधि न खाद। अत्र अव्ययपदं किम् अस्ति पश्यन्तु एव। नक्तं न अथवा नक्तं न द्वयमेव अथवा किमपि न। समुचित उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। नक्तं दधि न खाद, अत्र समुचितविकल्पः किं भवति? अत्र पश्यामः चेत् अत्र सम्यक् विकल्पः भवति नक्तं न
एतद्द्वयमेव अव्ययपदं भवति। यथा पश्यन्तु, नक्तम् इति रात्रिशब्दस्य पर्यायवाचिशब्दः अस्ति, नक्तम् इति। यथा रात्रि इति अव्ययं भवति, तद्वदेव नक्तमेव तस्यापि पर्यायवाचिशब्दम् अस्ति। नक्तम् इति अपि नक्तम् इति शब्दस्य अर्थं भवति रात्रि इति, न इति अपि किमस्ति, अव्ययपदमस्ति। अतः समीचीनम् उत्तरं भवति नक्तं न, द्वयमेव। परवर्ती प्रश्नं प्रति गच्छामः। हाँ, अशुद्धवाक्यं चिन्वतु। अत्र अशुद्धं वाक्यं किमस्ति, चिन्वतु एव। नास्ति पापमिथ्ययाः परं प्रातः भ्रमणं करणीयं, वृथा चिन्तनं मास्तु, पुनश्च सर्वदा सुखी भव। अत्र अशुद्धं किं वाक्यम् अस्ति पश्यन्तु इति वदति एव। अशुद्धं वाक्यम् अत्र किं भवति? समीचीनम् उत्तरं ये जानन्ति वक्तुं शक्नुवन्ति एव। अत्र किं भवितुमर्हति? पश्यामः चेत् अत्र सम्यक् विकल्पः भवति प्रथमविकल्पः एव। किमर्थं पश्यन्तु, मिथ्यायाः इति अस्ति, मिथ्या एक अव्ययपदम् अस्ति। अतः मिथ्या इति शब्दस्य पुनश्च षष्ठीविभक्ति अथवा पञ्चमीविभक्ति न भवति। अतः सम्यक् विकल्पः अत्र किं भवति? प्रथमविकल्पः एव। नास्ति पापं मिथ्ययाः परमिति, मिथ्ययाः स्थाने न भवेत्, मिथ्या इति केवलं भवेत्। तत्र मिथ्यायाः इति आगच्छति चेत् तत्र अशुद्धं भवति। अन्यं सर्वं पश्यन्तु, प्रातः भ्रमणीयं करणीयं, एतत् शुद्धं वर्तते। वृथा चिन्तनं मास्तु, एतदपि सम्यक् अस्ति। पुनश्च सर्वदा सुखी भव, एतदपि सम्यक् अस्ति। अथ एतदपि अशुद्धम् इति वक्तुं शक्नुमः। वृथया शुद्धं वाक्यं चिन्वतु। कृषकाणाम् अभावः पूरणीयः, हेलयः परिणामः भयङ्करः, मर्कटेन फलानि खादितानि, मित्राणां विवादः न सुखापः। एतेषु अशुद्धं वाक्यं किमस्ति एकवारं पश्यन्तु, अनन्तरं स्वयमेव शुद्धवाक्यमेव आगच्छति एव। प्रारम्भिकसमये पश्यन्तु, कृषकाणाम् अभावः पूरणीयः, नीयः इति अशुद्धं भवति, यतोहि पूरणीयः इति भवति। अन्यर् प्रत्ययस्य योगे पूरणीयः इति भवति, यतोहि रकार अस्ति, रकारात् परं नकार न आगच्छति, नकारस्य स्थाने णकारस्य आगमः भवति। अतः कृषकाणाम् अभावः पूरणीयः। हेलायाः परिणामः भयङ्करः, परिणामः इति अस्ति, परिणामस्य परिणाम इति भवेत्। अतः एतद् वाक्यमपि अशुद्धमस्ति। परवर्ती वाक्यमस्ति पश्यन्तु, मर्कटेन फलानि खादितानि। मर्कटेन इति न मर्कटेन इति भवति, यतोहि रकारात् परं पुनश्च कवर्गस्य आगमनम् अस्ति। अतः नकारस्थाने णकारस्य आगमनं भवति एव। परवर्ती प्रश्नः अस्ति, मित्राणां विवादः न सुखापः। अत्र तथा किमपि अशुद्धतां नास्ति, अतः सम्यक् विकल्पः अत्र भवति चतुर्थविकल्पः एव, मित्राणां विवादः न सुखावः इति। सत्त्वविधिसम्पर्के एकमपि अस्माकं स्वतन्त्र वीडियो अस्ति। यदि तद् न दृष्टवन्तः, ऐ बटन् मध्ये अहं स्थापयामि, प्लेलिस्ट् मध्ये अपि अस्ति, गत्वा भवन्तः तत् सत्रमपि द्रष्टुं शक्नुवन्ति एव। परवर्ती प्रश्नः अस्ति, परिवेशस्य परिष्कारः कर्तव्यः। सत्त्वविधिसम्पर्कात् अस्ति। ऋषिषु वाल्मीकिश्रेष्ठः, धनुष्टङ्कारः एकः विषमः रोगः। परवर्ती प्रश्नः अस्ति, वृद्धः विसर्णः सञ्जातः। अत्र समीचीनम् उत्तरं किं भवितुमर्हति, भवन्तः वक्तुं शक्नुवन्ति एव। परिवेशस्य शुद्धवाक्यम् अत्र किमस्ति, परिवेशस्य परिष्कारः कर्तव्यः, अथवा ऋषिषु वाल्मीकिः श्रेष्ठः। परवर्ती प्रश्नः अस्ति, धनुष्टङ्कार एकः विषमः रोगः, अथवा वृद्धः विसन्नः असञ्जातः। एतेषु शुद्धवाक्यं किं भवितुमर्हति? अत्र अशुद्धशब्दान् अहं प्रदर्शयामि, भवन्तः अपि पश्यन्तु। प्रारम्भिकसमये अस्ति परिष्कारः इति, यत्र अस्ति परिष्कारः, अत्र मूर्धन्यषकारस्य आगमनम् एव भवति एव। तद्वदेव ऋषिषु, अत्रापि ऋषिषु मध्ये अपि सकारस्य मूर्धन्यसकारस्य एव आगमनं भवति। परवर्ती समये धनुष्टङ्करे एकः विषमरोगः, अत्र एतद् वाक्यं शुद्धमस्ति। वृद्धः विषण्णः अभवत् सञ्जातः, अत्रापि सकारस्य एव दोषः अस्ति। अतः समीचीनविकल्पः अत्र किं भवति? तृतीयविकल्पः, धनुष्टङ्कारः एकः विषमः रोगः। अयं विकल्पः एव शुद्धं भवति एव। सर्वत्रापि योग्यः अपि भवति, धनुष्टङ्कारः एकः विषमः रोगः इति। अन्य सर्वत्र एव सत्त्वविधिः एतस्य एव अशुद्धता एव भवति एव। परवर्ती प्रश्नः अस्ति, का आपस्तु बुद्धिदात्री विलासस्य समुचितशिक्षा मित्रमण्डली एतासु कापि न। पश्यामः चेत् अत्र समीचीनविकल्पं भवति। समुचितशिक्षा एव किं भवति? आपस्तु इत्युक्ते असुविधासमये,
अथवा समस्या समये बुद्धिदात्री भवति। विद्या किं भवति अथवा समुचितशिक्षा आवश्यकसमये एव बुद्धिदात्री भवति। अन्ये सर्वे न आगच्छन्ति समस्या समये, अन्येषां दुरागमनं भवति, किन्तु एका एव अस्ति विद्या, या खलु किं करोति अथवा शिक्षा समस्या समये अपि सहायतां करोति। परवर्ती प्रश्नं पश्यामः। सप्तमः प्रश्नः किम् अस्ति? संस्कृतभाषायाः आदिवाङ्मयः भवति। रामायणम्, अष्टाध्यायी, ऋग्वेदः, यजुर्वेदः। अत्र स्क्रीन् मध्ये सम्यक् कार्यं न करोति, अहं बहु प्रयत्नं करोमि, सम्यक् रूपेण न दृश्यते, तथा लेखितुमपि अत्र न पारयामि अहं। संस्कृतभाषायाम् आदिवाङ्मयः भवति रामायणम्, अष्टाध्यायी, ऋग्वेदः, यजुर्वेदः। आदिवाङ्मय इत्युक्ते साहित्यसम्बन्धीय प्रश्नं करोति। अत्र एतत् किञ्चित् अवगच्छन्तु एव। आद्य व्याकरणग्रन्थः कः इत्युक्ते अष्टाध्यायी भवति। पुनश्च प्रथमं गद्यसाहित्यम् इत्युक्ते तत्र यजुर्वेदः आगच्छति। प्रथमं व्याकरणग्रन्थः इत्युक्ते अष्टाध्यायी आगच्छति। प्रथमं वेदः इत्युक्ते ऋग्वेदः आगच्छति। अतः आदिवाङ्मयः अत्र कः अस्ति इत्युक्ते अत्र रामायणमेव भवति। रामायणमेव आदिवाङ्मयः इति प्रसिद्धं भवति। परवर्ती प्रश्नः अस्ति कः वाक्यपदीयकारः? बाणभट्टः, भट्टोजिदीक्षितः, भर्तृहरिः, पाणिनिः। अत्र पश्यामः चेत् सम्यक् विकल्पः अत्र भवति एव। वाक्यपदीयकारः भर्तृहरिः भवति। भर्तृहरेः कृतित्रयम् इतोपि प्रसिद्धम् अस्ति। एकमस्ति शतकत्रयम् अपि नाम्नापि तत् प्रसिद्धं वर्तते। नीतिशतकं, शृङ्गारशतकं, पुनश्च वैराग्यशतकम्। एवं प्रकारेण तस्य कृतित्रयमेव सम्प्रति समाजे समुपलभ्यते। तेन सह अपि प्रसिद्धम् अस्ति। अन्येषां विषये अपि किञ्चित् जानीमः एव। बाणभट्टस्य तद्वत् एव हर्षचरितं, चण्डीशतकं, पुनश्च कादम्बरी, एतत् कृतित्रयं तस्य प्रसिद्धं भवति एव। तत्र कादम्बरी मध्ये अपि शुकोपनिषत् इति अपि एकः अस्ति। कदाचित् तदपि प्रश्नं करोति, शुकोपनिषत् कस्मात् गृहीतः अस्ति अथवा शुकोपनिषदस्य रचनाकारः कः, एतदपि अस्माकं ज्ञातव्यमेव। तद्वदेव पाणिनि इत्यस्य तु अष्टाध्यायी व्याकरणमेव प्रसिद्धं भवति। अत्र सम्यक् विकल्पः अस्ति भर्तृहरिः इति। परवर्ती प्रश्नं प्रति गच्छामः। निम्नोक्तेषु भाषापरिवारस्य शतं वर्गे नास्ति। भाषापरिवारस्य भाषापरिवारस्य वर्गद्वयं भवति। एकं भवति शतं वर्गः, अन्यम् एकं भवति केण्टोम् वर्गः इति। अतः भाषापरिवारस्य शतं वर्गमध्ये कः न आगच्छति इति प्रश्नं करोति एव। सम्पूर्ण भारतीयभाषापरिवारं पश्यामः चेत् तस्य भागद्वयं भवति। एकं भागं किं भवति? शतं वर्गः, अन्य एकं भागं भवति केण्टम् वर्गः। शतं वर्गमध्ये केवलं भारतीयभाषा, इरानीभाषा च सन्ति, किन्तु केण्टम् वर्गे मध्ये केलेस्टिक् शाखा, ग्रीक् शाखा, इटालिक् शाखा अस्ति। केलेटिक् शाखायाः एव भागद्वयं भवति, जर्मनी भाषा, इङ्ग्राजी भाषा। अतः शतं वर्गमध्ये का भाषा अस्ति, का भाषा नास्ति, क्षम्यतां, का भाषा नास्ति इत्युक्ते शतं वर्गमध्ये इङ्ग्राजी भाषा एव न आगच्छति। अन्य सर्वभाषाः यथा इरानी भाषा एव तु तत्र शतं वर्गस्य कश्चन अंशः अस्ति एव। इरानी शाखा पुनश्च भारतीयशाखा, अतः सा भाषा भवति। इरानी शाखायाः एव भिन्नभिन्न नाम शाखाः सन्ति, यथा तत्र यूनाटिक् शाखा, प्राचीन फार्सी, आधुनिक फार्सी, एते सर्वे भवन्ति। अतः अत्र सम्यक् विकल्पः अस्ति इङ्ग्राजी भाषा इति। इङ्ग्राजी भाषा शतं वर्गे न इतोपि तत्र आगच्छति, केण्टम् वर्गमध्ये एव आगच्छति एव। परवर्ती प्रश्नं पश्यन्तु। संस्कृतभाषायाः मातृशब्दः जर्मनी भाषा कुतः सङ्गृहीतः भवति? अयं प्रश्नः बहुवारम् अपि अस्माकं OSCET मध्ये प्रश्नं करोति एव। अतः एतत् प्रश्नमत्र वयम् उपस्थापितवन्तः। संस्कृतभाषा मातृशब्दः जर्मनी भाषायाः कुतः सङ्गृहीतः अस्ति इति प्रश्नं करोति एव। अत्र पश्यामः चेत् मुट्टर्, MUTTER, एतदेव सम्यक् विकल्पः भवति एव। आङ्ग्लभाषायाः मदर् इति भवति, किन्तु जर्मनी भाषायां मुट्टर्, MUTTER एव सम्यक् विकल्पः भवति। परवर्ती प्रश्नं प्रति गच्छामः, पश्यामः किमस्ति। निम्नोक्तेषु का आर्यभाषा अन्तर्भुक्ता न? भारतीयभाषा नाम भागद्वयं भवति। एकमस्ति आर्यभाषा, अन्य एकं भवति द्राविडभाषा। आर्यभाषाणां जननी या भवति सा भवति संस्कृतभाषा। द्राविडभाषा नाम भगिनीवत् एव अस्ति। द्राविडभाषा इत्युक्ते द्राविडप्रदेशे इदानीं याः भाषा प्रचलन्ति, यथा तेलुगु, तमिळि, कन्नड, मलयालम्, एताः नाम भाषाणां जननी भगिनी भवति एव संस्कृतभाषा। अतः ताः सर्वाः भाषा भवति द्राविडभाषा इति। अत्र पश्यन्तु, निम्नोक्तेषु का भाषा आर्यभाषा अन्तर्भुक्ता न? हिन्दी, अहमिया, ओडिया, तेलुगु।
एताः त्रयः यथा हिन्दीभाषा, अहमीया भाषा, ओडिया भाषा, एताः तिस्रः भाषाः किं भवन्ति, संस्कृतभाषायाः एव, संस्कृतभाषात् एव उत्पन्नाः सन्ति। अतः एताः भाषाः आर्यभाषायाः अन्तर्भुक्ताः सन्ति। किन्तु तेलुगुभाषा किमस्ति, तेलुगुभाषा भवति अस्माकं द्राविडभाषायाः अंशः, अतः सम्यक् विकल्पः अत्र भवति तेलुगु इति। तेलुगुभाषा अस्माकं आर्यभाषाणाम् अन्तर्भुक्ता नास्ति एव। परवर्ती प्रश्नं प्रति गच्छामः। कालिदासस्य कः काव्यग्रन्थः भारतस्य भौगोलिकसीमां दर्शयति? कालिदासस्य का कृतिः अस्ति अथवा कः काव्यग्रन्थः अस्ति यः भारतस्य भौगोलिकस्थितिं दर्शयति? पश्यामः चेत् तत्र समीचीनविकल्पः भवति कुमारसम्भवः इति। अन्ये सर्वे विकल्पाः पश्यन्तु, ऋतुसंहारः, रघुवंशः, मेघदूतं, सर्वे विकल्पाः एव कालिदासस्य एव सन्ति। किन्तु तथापि भारतस्य भौगोलिकस्थितिं कः दर्शयति इत्युक्ते तत्र कुमारसम्भवः एव दर्शयति। कुमारसम्भवे कार्तिकेयस्य जन्मस्य वृत्तान्तः तत्र वर्णितः अस्ति। पुनश्च हिमालयपर्वतविषये, इमे सर्वे विषयाः तत्रैव वर्णिताः सन्ति एव। ऋतुसंहार इति तत्र ऋतुसंहारखण्डकाव्ये तत्रापि भवन्तः द्रष्टुं शक्नुवन्ति, ऋतूनां विषये तत्र अधिकाधिकवर्णनम् अस्ति एव। कालिदासस्य विषये सामान्यरूपेण वदामि, तस्य कृतीनां विषये वदामि। कालिदासस्य सप्तकृतयः प्रसिद्धाः सन्ति, यथा तेषु महाकाव्यद्वयम् इत्युक्ते एकं भवति रघुवंशः, पुनश्च कुमारसम्भवः, द्वितीयमस्ति रूपकत्रयम् इत्युक्ते तत्र अभिज्ञानशाकुन्तलं, मालविका अग्निमित्रं, पुनश्च विक्रमोर्वशीयं। तृतीयं भवति खण्डकाव्यद्वयम्, एकं मेघदूतं, पुनश्च अस्ति ऋतुसंहारः। मेघदूतस्य सम्पर्के सम्प्रति वयं प्रतिदिनं कक्षां कुर्मः, एकमेकं श्लोकं प्रेषयामः। यदि एतावत् भवन्तः तत्सर्वं न दृष्टवन्तः, उपरि ऐ बटन् मध्ये मेघदूतस्य सम्पूर्ण प्लेलिस्ट् अस्ति, गत्वा द्रष्टुं शक्नुवन्ति एव। अत्र समुचितविकल्पः कुमारसम्भवः इति भवति। परवर्ती प्रश्नः अस्ति, श्रीजगन्नाथविश्वविद्यालयः कदा निर्मितः? श्रीजगन्नाथविश्वविद्यालयस्य निर्माणं कस्मिन् वर्षे भवति इति प्रश्नं करोति एव। समीचीनम् उत्तरं ये जानन्ति वक्तुम् अर्हन्ति एव। श्रीजगन्नाथसंस्कृतविश्वविद्यालयस्य निर्माणं कस्मिन् वर्षे भवति? 1983 अथवा पुनश्च वदति 1981, 1982, 1985। समीचीनम् उत्तरम् अत्र किं भवति भवन्तः वक्तुं शक्नुवन्ति एव। अत्र पश्यामः चेत् सम्यक् विकल्पः अस्ति 1981 तमवर्षे। 1981 तमवर्षे एव श्रीजगन्नाथसंस्कृतविश्वविद्यालयस्य निर्माणं भवति। तस्य निर्माणकार्यं तदानीन्तन मुख्यमन्त्री जाह्नवीपल्लवपट्नायक् महोदयेनैव कृतमेव। तदपि तद्दिनमपि आसीत् हेरापञ्चमी इति, एतावदपि अहं तस्य आर्टिकल् मध्ये दृष्टवान्। हेरापञ्चमी इति दिनाङ्के नक्षत्रे, क्षम्यतां, तिथ्यामेव, हेरापञ्चमी तिथ्यामेव ते श्रीजगन्नाथविश्वविद्यालयस्य एव निर्माणं कुर्वन्ति तदानीन्तन मुख्यमन्त्री। सः अपि संस्कृतप्रियः आसीत् एव। तद्वदेव इतोपि एकः प्रश्नः तत्र महत्त्वपूर्णः भवति। 12+2 वर्षे तत्र श्रीजगन्नाथविश्वविद्यालये शिक्षाशास्त्रविभागस्य अपि आरम्भः भवति एव। एतदपि स्मरणे स्थापनीयमेव। परवर्ती प्रश्नं प्रति गच्छामः। कदा माक्स्मुलर् महोदयः ऋग्वेदस्य अनुवादं प्रकाशितवान्? ऋग्वेदस्य अनुवादं कस्मिन् वर्षे कस्मिन् समये माक्स्मुलर् महोदयः करोति इति प्रश्नं करोति एव। अत्र पश्यन्तु 1857, 1856, 1864, 1865 एवं प्रकारेण तत्र 4 विकल्पाः सन्ति। किन्तु यदि पश्यामः चेत् भिन्नभिन्नपुस्तके अपि एतस्य भिन्नभिन्नसमयः अपि कालः अपि निर्धारितः अस्ति। केषुचित् स्थानेषु 1857 इति अस्ति, केषुचित् स्थानेषु 1867 इति अस्ति। अतः यतोहि 1857 इति अत्र उल्लिखितः अस्ति, 1857 इति विकल्पेन सह वयं गच्छामः। अन्यथा भिन्नभिन्नस्थाने भिन्नभिन्न अपि विकल्पाः अपि तत्र उल्लिखिताः अपि भवन्ति एव। परवर्ती प्रश्नः अस्ति, 1786 तमवर्षे भारतस्य राजधानी किम् आसीत्? 1786 तमे वर्षे यदा इङ्ग्लेण्ड् देशस्य या राणी भवति सा भारतं प्रति आगच्छति, तस्मात् कारणात् तस्मिन् समये भारतस्य राजधानी किम् आसीत्? मुम्बै, देहल्ली, कोल्कता, अहमदाबाद्। पश्यामः चेत् अत्र समुचितविकल्पः भवति कोल्कता इति। तस्मिन् समये ते कोल्कता मध्ये एव गमनागमनस्य व्यवस्था आसीत् समुद्रमार्गेण, अतः ते कोल्कतामेव किं कृतवन्तः, भारतस्य राजधानीरूपेण उद्घोषितवन्तः एव। परवर्ती प्रश्नं प्रति गच्छन्तु। अष्टाध्यायी रचयिता महर्षि पाणिनि, भाषावैज्ञानिकाः किं वदन्ति? अष्टाध्यायी इति ग्रन्थस्य रचनाकारः महर्षि पाणिनिं भाषावैज्ञानिकाः किं वदन्ति? फादर् ऑफ संस्कृत, फादर् ऑफ ग्रामर, गॉड ऑफ संस्कृत, गॉड ऑफ ग्रामर। पश्यामः चेत् तत्र समुचितविकल्पः भवति
अष्टाध्यायी रचयिता महर्षि पाणिनिं भाषावैज्ञानिका फादर ऑफ ग्रामर इति वदन्ति। व्याकरणस्य जनकः इति तं वदन्ति। व्याकरणजनकः कः इत्युक्ते पाणिनि एव भवति एव। परवर्ती प्रश्नं पश्यन्तु। कस्य अनुवादं चार्ल्स विल्सन महोदय कृतवान्? चार्ल्स विल्सन महोदय, अत्र किञ्चित् टङ्कणदोषः अस्ति एव। चार्ल्स विल्सन महोदय कस्य अनुवादं कृतवान् इति अत्र प्रश्नं करोति एव। पश्यन्तु किं किम् उल्लिखितम् अस्ति। अष्टाध्यायी अथवा श्रीमद्भगवद्गीता, कथासरित्सागरः अथवा ऋग्वेदः। चार्ल्स विल्किन्स् स्थाने विल्सन् इति अभवत् एव, भ्रमवशात् एव। अत्र पश्यामः चेत् अत्र समुचीनम् अत्र किञ्चित् परिवर्तनीयम् आसीत् एव। टङ्कणदोषः सामान्य अस्ति एव। अष्टाध्यायी इत्युक्ते पाणिनि अष्टाध्यायी इति ग्रन्थस्य रचनाम् अनुवादं कृतवान्। श्रीमद्भगवद्गीता अथवा कथासरित्सागरः अथवा ऋग्वेदः। अत्र पश्यामः चेत् समीचीनम् उत्तरं भवति श्रीमद्भगवद्गीता इति। अत्र समुचितविकल्पः अस्ति श्रीमद्भगवद्गीता। अत्र किञ्चित् परिवर्तनीयम् आसीत् एव, श्रीमद्भगवद्गीता इति भवति। तेन सह स हितोपदेशस्यपि अनुवादं कृतवान्। तस्य अनुवादकालः कः अस्ति इति चर्चामध्ये भवति। कदाचित् 1785 एव भवति तस्य अनुवादकालः भवति। 1785 तमवर्षे एव सः रचनां करोति। अत्र सम्यक् लेखनकार्यं न भवति एव स्क्रीन् मध्ये। श्रीमद्भगवद्गीता इति अत्र सम्यक् विकल्पः भवति एव। तस्यापि कृतिद्वयं भवति। एकमस्ति श्रीमद्भगवद्गीताया अनुवादः, पुनश्च हितोपदेशस्यापि अनुवादं सः कृतवान् 1785 तमवर्षे एव। सम्प्रति परवर्ती प्रश्नं प्रति गच्छामः। प्राथमिकस्तरे छात्रान् पञ्चतन्त्रहितोपदेशपाठनस्य किम् उद्देश्यम् अस्ति? लघुबालानां कृते किमर्थं हितोपदेशः, पञ्चतन्त्र इत्यादि कथा वयं पाठयामः? ज्ञानात्मकलक्ष्यं दृष्ट्या अथवा भावात्मकलक्ष्यं, कौशलात्मक अथवा किमपि न? अत्र पश्यामः चेत् समीचीनविकल्पं भवति एव। प्राथमिकस्तरे छात्रान् वयं पञ्चतन्त्रहितोपदेशपाठनस्य एकं मुख्यं लक्ष्यम् अस्माकं भवति ज्ञानात्मक इति। छात्राणां ज्ञानस्य अभिवर्धनं भवतु। छात्राः पञ्चतन्त्रहितोपदेश इत्यादि नाम कथाः पठित्वा अग्रे अपि ते संस्कृतं प्रति तेषां रुचिवर्धनं भवतु, पुनश्च तेषामपि विषयस्य अपि ज्ञानवर्धनं भवतु। तदेव अस्माकं लक्ष्यम् अत्र अस्ति एव। अतः प्राथमिकस्तरे हितोपदेश, पञ्चतन्त्र इत्यादि कथापाठनस्य मुख्यं लक्ष्यमस्ति ज्ञानात्मक इति। परवर्ती प्रश्नः अस्ति शिक्षणप्रणाली कथिता भवति? चतुर्धा, त्रिधा, द्विधा, पञ्चधा। अत्र कार्यमेव न करोति स्क्रीन् सम्यक् रूपेण। पश्यामः चेत् तत्र समीचीनं विकल्पः भवति। शिक्षणप्रणाली अस्माकं द्विधा भवति। एका प्रणालिका अस्ति लेखनप्रणाली, अन्य एका प्रणाली अस्ति मौखिकप्रणाली। कदाचित् तदपि जनाः ग्रहणात्मकपद्धतिः अथवा अभिव्यक्त्यात्मकप्रणाली अपि वदन्ति। अत्र सम्यक् विकल्पः द्विधा इति। एकं लिखितम्, अन्यम् एकं मौखिकं भवति एव। कौशलानां विषये पृच्छति चेत् तत्र भवन्तः चत्वारि कौशलानि सन्ति इति वक्तुं शक्नुवन्ति, किन्तु प्रणालीविषये पृच्छति चेत् द्विधा शिक्षणप्रणाली भवति एव। एकं प्रारम्भिकसमये भवति अथवा प्रारम्भिकशिक्षणप्रणाली मौखिकं, पुनश्च लिखितम्। अन्तिमं प्रश्नं पश्यामः। सम्प्रति 20 प्रश्नः अस्ति। शान्तचित्तश्रवणं कस्य श्रवणस्य अन्तर्भुक्तं भवति? शान्तचित्तश्रवणं श्रवणकौशलसम्पर्कीय प्रश्नः अस्ति एव। शान्तचित्तश्रवणं कस्य श्रवणस्य अन्तर्भुक्तं भवति? सामान्यं, चयनात्मक, पर्याप्त अथवा एकाग्र? अत्र पश्यामः चेत् सामान्यरूपेण एकवारम् अवगच्छन्तु। श्रवणकौशलं द्विविधम् अस्ति। एकम् अस्ति सामान्यश्रवणम्, अन्यम् एकम् अस्ति चयनात्मकश्रवणम् इति। सामान्यश्रवणमपि तत्रापि भिन्नभिन्नगणेषु विभक्तः सन्ति। यथा पञ्चभागेषु विभक्तः। तत्र सामान्यश्रवणस्य भवति एकं पर्याप्तगतश्रवणं, पर्याप्तश्रवणं, शान्तचित्तश्रवणं, एकाग्रश्रवणम्, अनौपचारिकश्रवणं, पुनश्च बाधाहीनश्रवणम्। अत्र प्रश्नमस्ति शान्तचित्तश्रवणं कस्य श्रवणस्य अन्तर्भुक्तः अस्ति? शान्तचित्तश्रवणः अन्तर्भुक्तः भवति सामान्यश्रवणस्य एव। यतोहि श्रवणं द्विविधम् उक्तवान्। एकं सामान्य, अन्यम् एकमस्ति चयनात्मक। पुनश्च पर्याप्त, एकाग्र, एतद्द्वयमपि सामान्यश्रवणस्यपि अन्तर्भुक्ताः सन्ति। चयनात्मकश्रवणस्य अन्तर्भुक्ताः के सन्ति इत्युक्ते तत्र समस्यामूलकः, पुनश्च नूतनशब्दग्रहणः, संरचनात्मकः पदं, व्याकरणरूपं, सन्दर्भवाक्यम्, इमे सर्वे भवन्ति चयनात्मकश्रवणस्य अन्तर्भुक्ताः। मित्राणि, एतदेव अद्यतनसत्रमासीत्, यत्र वयं बहूनां प्रश्नान् अत्र आलोचनां कृतवन्तः। यद्यपि संस्कृतभाषामनोविज्ञानसम्पर्के केचित् न्यूनाः प्रश्नाः आसन्, तथापि अग्रिमसत्रे OSSC सम्बन्धीयप्रश्नाः कीदृशाः भवन्ति
तादृशान् प्रश्नान् आलोचनां कुर्मः। बहुदिनात् परं पुनः करिष्यामः। सम्प्रति अहं हरियाणां प्रदेशं गच्छामि। तत्र कार्यं समाप्य यदा आगच्छामि तस्मिन् समये पुनश्च नूतनसत्रे नूतनान् प्रश्नान् आलोचनां कुर्मः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वदतु संस्कृतं, वन्दे मातरम्। धन्यवादः मित्राणि, नमस्कारः, शुभरात्रि, शीघ्रं पुनः मिलामः।